2015 एप्रिल मासः सम्भाषणसन्देशः बालमोदिनी। किं व्यर्थव्ययेन आडम्बरेण वा? कथाकारः सत्यदेवः। कश्चन राजा, तस्य शासनम् उत्तममेव आसीत्। जनाः अपि तस्य शासनस्य प्रशंसां कुर्वन्ति स्म। कदाचित् सः अचिन्तयत्, मम मरणस्य अनन्तरम् अपि जनाः यथा मां विस्मरेयुः, न तथा एकं सुन्दरं स्मारकं निर्मातव्यम्। तत् सुन्दरे मण्डपे भवेत्। स च मण्डपः रमणीये उद्याने तिष्ठेत्। उद्यानं द्रष्टुम् आगताः जनाः मण्डपं, तदन्तः स्थितं स्मारकं च दृष्ट्वा मां, मया अनुष्ठितानि कार्याणि च स्मरेयुः इति। एतद्विषये सः मन्त्रिपरिषदः पुरतः चर्चाम् अकरोत्। सर्वे सभासदः एतं प्रस्तावं सहर्षम् अङ्गीकृतवन्तः। तावता उत्थितः प्रधानमन्त्री स्वस्य कोषात् एकं शिलाखण्डं निष्कास्य राज्ञे दर्शयन्, प्रभो, एषा शिला कदा जाता, कुत्र उत्पन्ना, अत्र कथम् आगता, एतत् रूपं कथं प्राप्तम् इत्यादिकं वक्तुं किं शक्येत इति अपृच्छत्। क्वापि नदीतीरे एषा स्थिता स्यात्। प्रवहेण आनीता सा भवता प्राप्ता इत्येतावत् एव वयं वक्तुं शक्नुयाम। ततोऽधिकं विवरणं न ज्ञायेत इति अवदत् राजा। अग्रे एतस्य दशा का भवेत् इति केनापि किं ज्ञायेत? मन्त्री पुनः अपृच्छत्। तत्तु ज्ञातुं न शक्यम्। राजा अवदत्, प्रभो, अस्माकं जीवनमपि एतादृशमेव ननु? एषा जीवनयात्रा कदा आरब्धा? इदानीं यत् शरीरस्वभावादिकं दृश्यते तत् कथं प्राप्तम्? अग्रिमेषु जन्मसु अस्माकं कीदृशी दशा स्यात् इत्यादिकं केनापि न ज्ञायते। भगवतः कृपया एतत् शरीरादिकं प्राप्तम्। अतः तदीयसृष्टेः उपकाराय तन्नाम लोकोपकाराय स्यात् अस्माकं समग्रमपि जीवनम्। यदि अस्मासु सत्वं स्यात् तर्हि रूपान्तरप्राप्तिसमये उत्तमं स्वरूपं प्राप्येत। अन्यथा तु जीवनस्य न किमपि प्रयोजनम्। अस्य समाप्तिविषये आडम्बरादिचिन्तनं सर्वथा व्यर्थम्। धैर्येण अप्रियमपि सत्यम् उक्तवतः वृद्धमन्त्रिणः मुखं दृष्टवन्तः अन्ये मन्त्रिणः। राजा क्षणं यावत् विरम्य पुनः अवदत्, मन्त्रिवर्य, भवता स्पष्टवादिताम् आश्रयता यत् उक्तं तत् युक्तमेव। मया किं करणीयं, किं न करणीयम् इति सम्यगेव स्मारितं भवता इति। कथा समाप्ता।